श्री आदिवराहस्तोत्रं स्तोत्रम् भूदेवी कृतं धरन् उवाच नमस्ते देवदेवे स वराह वदनाच्युत वज्रशृङ्गमहाभुज उद्धृतां सिद्धया देव कल्पादौ सागर सहस्रबाहूना विष्णो धारयामि जगन्त्यहम् अनेकदिव्याभरणयज्ञसूत्र विराजित अरुणारुणां बरदर दिव्यरत्नविभूषित उद्यद्भानुप्रतीकाश पादपद्म नमो नमः बालचन्द्राभदं राघ्र महाबल पराक्रम दिव्य चन्दनलिब्दाङ्ग तप्त काञ्चन कुण्डल इन्द्रनीलमणिमाङ्गध विभूषित वज्रदंशाग्र निर्भिन्न हिरण्याक्ष महाबल तरिकाभि तां राक्षसामस्वन मनोहर श्रुतिसीमन्त भूषात्मन् सर्वात्मन् चारु विक्रम वन्दितायतलोचन सर्वविद्यामयाकार शब्दातीत नमो नमः आनन्दविग्रहानन्तकालकाल नमो नमः इति श्रीस्कन्दपुराणे वेङ्कटाचलमहात्म्ये श्री, श्री आदिवराहस्तोत्रं सम्पूर्णम्